वन्दे संस्कृतमातरम् स्वस्ति श्री शुभकृत्नाम संवत्सरस्य पुष्य बहुलषष्ट्याः गुरुवासरस्य तदनु त्रयोविंशत्युत्तर द्विसहस्रतम वर्षस्य जनवरी द्वादश दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साई सरस्वती, वार्ता संपादकः सामल मोहनः। सर्वेभ्यः संस्कृत वार्ता वीक्षकेभ्यः संस्कृत भारती संस्कृत नित्य वार्ता समाहारस्य पक्षतः स्वामी विवेकानंद महोदयस्य जन्मदिवसस्य राष्ट्रीय युवजनोत्सवस्य हार्दाः शुभाशयाः। अद्यतन वार्ताः। अली इरानी, सुजय कुमार मित्रा इत्येतौ भारतीयौ गत डिसेम्बर मासस्य चतुर्थ दिनांके यात्राम् आरभ्य केवलं त्रिसप्तति घंटासु एव सप्त खंडानि पारयित्वा गिन्नस् पुस्तके विशेष स्थानं प्राप्तवन्तौ। अद्य स्वामी विवेकानंद महोदयस्य जन्मदिवसः वर्तते। एषः महोदयः त्रिषष्ट्यधिक अष्टशतोत्तर एकसहस्रतम वर्षस्य जनवरी द्वादशे दिनांके बंगाल राज्यस्य कोलकाता नगरे जन्म प्राप्य प्रपंचस्य अनेकेषु देशेषु हिंदू संस्कृत्याः सनातन धर्मस्य च प्रचारं कृतवान् आसीत्। भारत पे संस्थायाः संस्थापकः अश्नीर ग्रोवर महोदयः विनूतनां स्टार्टअप यूनिकॉर्न संस्थां प्रारभ्य तस्यां पञ्चाशत् उद्योगिनः नियोजयिष्यति। क्रमशः पञ्चवर्षाणि यावत् ये कार्यं कुर्वन्ति तेभ्यः मर्सिडीस् बेन्स् कार्यानमेकम् उपायनरूपेण प्रदास्यामः इत्येवम् अश्नीर ग्रोवर महोदयः ह्यः सूचितवान्। दक्षिणभारतस्य आरआरआर चलचित्रस्य नाटु नाटु गीताय ह्यः गोल्डन ग्लोब पुरस्कारः सम्प्राप्तः। अस्मिन् अवसरे प्रधानी मोदी महोदयः अन्ये च चलचित्र प्रमुखाः आरआरआर चलचित्रगणं भूरि प्रशंसितवन्तः। तमिलनाडु राज्यस्य अन्नामलै विश्वविद्यालयस्य सेंटर फॉर एरोस्पेस परिशोधक विभागः एससी एसटी हरिजनेभ्यः एकपञ्चाशत् सहस्र मूल्ययुक्तां ड्रोन संचालन विद्यां निःशुल्क रूपेण प्रबोधयितुं परह्यः निर्णयं स्वीकृतवान्। आंध्र प्रदेशस्य श्रीशैल क्षेत्रे अद्य मकर संक्रांति पर्वदिनस्य अवसरे ब्रह्मोत्सवाः आरप्स्यन्ते। एतेषु सप्तदिवसीय ब्रह्मोत्सवेषु प्रतिदिनं भ्रमराम्बिका मल्लिकार्जुन स्वामिनः विशेष पूजाः प्रचलन्ति इति। तेलंगाणायाः नूतन प्रधान कार्यदर्शी रूपेण श्रीमती शांति कुमारी महोदया ह्यः नियोजिता अभवत्। प्रमाण स्वीकरणानन्तरं एषा देशे एव प्रथम महिला प्रधान कार्यदर्शी रूपेण विशेष ख्यातिं प्राप्स्यति इति। इति वार्ताः। अद्यतनं सुभाषितम्। उत्तमः क्लेश विक्षोभं क्षमा सोढुं नहि तरः मणिरेव महाशाण घर्षणं न तु मृत्कणः। भावः। यथा महाशानस्य घर्षणं वज्रं सोढुं शक्नोति किन्तु मृत्कणः न शक्नोति, तथा एव कष्टानि अभिमुखीकर्तुं महात्मनः शक्नुवन्ति किन्तु सामान्याः न शक्नुवन्ति इति।